हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य अष्टमं दिनम्। अत्र प्रथमाध्याये षट् श्लोकान् वयं दृष्टवन्तः। इधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः इत्येतावत्पर्यन्तम्। ततः परं सप्तमं श्लोकं वयम् आरब्धवन्तः। अत्र षट् श्लोकपर्यन्तं तत्र पाण्डवपक्षस्य वर्णनं दुर्योधनेन क्रियते इति ज्ञेयम्। ततः परं सप्तमश्लोकादारभ्य एकादशश्लोकपर्यन्तं तत्र कौरवपक्षे वर्णनं क्रियते, तथा कौरवपक्षेन किं करणीयम् इत्यपि तत्र उच्यते इति विशेषः। ततः परं पुनः द्वादशतः नवदशपर्यन्तं तत्र पुनः के कान् शङ्खान् वादितवन्तः एवं तत्र विषयः वर्तते। ततः परं अन्यः विषयः आरभ्यते इति ज्ञेयम्। सप्तमं श्लोकं वयम् आरब्धवन्तः। तत्र पदच्छेदम्, अन्वयं, सामान्य अर्थं च वयं दृष्ट्वा वयं समापितवन्तः। पुनः तत्र केचन विषयाः अस्माभिः ज्ञातव्याः आसन्। अहं गतकक्षायां वक्तुं विस्मृतवान्, अतः अत्र अहं स्प्रष्टुमिच्छामि। अत्र प्रथमम् एकं तु अस्माभिः ज्ञातं, पूर्वं तेन पाण्डवपक्षस्य वर्णनं कृतं। तत्र पुनः कौरवपक्षस्य वर्णनं कर्तुं सः इच्छति। सः अधिकं पाण्डवपक्षस्य विवरणं दत्तवान्, तत् समीचीनं नास्ति इति कौरवपक्षस्य अपि विवरणं दातुम् इच्छति, तथा करोति। तत्र अस्माकमपि विशिष्टाः सेनापतयः सन्ति, तान् अहं वदामि इति सः वदति। तथा अस्माकं पक्षे ये नायकाः सन्ति तान् अपि भवतां संज्ञार्थम् अहं वदामि इति सः उक्तवान्। अत्र संज्ञार्थम् इति ज्ञानेन तद् ज्ञायते, अत्र वस्तुतः द्रोणः जानाति एव, तथापि संज्ञार्थं फार् द नेम् सेक् एषः कानिचन नामानि वदति। तथा नामानि उक्त्वा ते अपि अस्माकं पक्षे विशिष्टाः नायकाः सन्ति, अतः अस्माकं सेना अपि बलिष्ठा वर्तते इति अत्र भावः। पुनः अत्र अस्माकं तु इति अव्ययप्रयोगः कश्चन वर्तते। तत्र कैश्चित् व्याख्याकर्तृभिः एवम् उक्तम्, अत्र पूर्वं दुर्योधनस्य भयं जातं, पुनः तस्य भयनिवारणार्थं स्वयमेव तत्र अस्माकमपि विशिष्टाः नायकाः सन्ति इति भयनिवारणार्थं तत्र तु शब्दः प्रयुक्तः इति केचन वदन्ति। तथा अन्यत्र द्विजोत्तम इति प्रयोगः दृश्यते। अत्र द्विजेषु उत्तमः, ब्राह्मणेषु उत्तमः इति उच्यते। अत्रापि कश्चन दौष्ट्यपक्षः दृश्यते, यत्र दुर्योधनः द्रोणं किञ्चित् अपमानं कर्तुम् अत्र द्विजोत्तमशब्दप्रयोगं कृतवान् इति। कथमिति चेत् अत्र वस्तुतः अत्र एतत् युद्धक्षेत्रं वर्तते, अत्र क्षत्रियाणामेव कार्यं ते एव समर्थवन्तः सन्ति। भवान् तु ब्राह्मणेषु उत्तमः, अन्यस्मिन् पक्षे भवतः प्रीतिः अस्ति, अतः कथम् अत्र जयः भवति इत्येवम् आक्षेपेण तत्र तथा द्विजोत्तमशब्दप्रयोगः कृतः इति कश्चन दौष्ट्यपक्षः, दौष्ट्यपक्षः तत्र दृश्यते व्याख्यानेषु। सायमेव विषयः अत्र वर्तते। अत्र पुनः व्याख्यानेषु क्वचित् दृष्टं मया। अत्र तु स्पष्टम् उच्यते, यथा संज्ञार्थमेव असङ्ख्येषु तेषु मध्ये कतिचिन्नामभिः गृहीत्वा परिशिष्टान् उपलक्षयितुं विज्ञापनं करोमि, न तु अज्ञातं किञ्चित् तव ज्ञापयामि इति दुर्योधनस्य वादः अत्र। अस्तु, अग्रिमश्लोकः। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च। अत्र पदच्छेदः। भवान्, भीष्मः,
च कर्णः च कृपः च समितिञ्जयः अश्वत्थामा विकर्णः च सौमदत्तिः तथा एव च। अस्तु, पुनः अत्र अन्वयं पश्यामश्चेत् अत्र सन्ति इति क्रियापद अध्याहारः क्रियते। अत्र के सन्ति इति दुर्योधनः वदति। भवान् अस्ति, भीष्मः अस्ति, तथा भवान्, भीष्मः, कर्णः, समितिञ्जयः च, कृपः, अश्वत्थामा, विकर्णः तथैव च सौमदत्तिः सन्ति इति सरल अन्वयः तत्र दृश्यते। अर्थः अवगतः। पूर्वस्मिन्नेव श्लोके सः उक्तवान् अस्माकं पक्षे विशिष्टाः जनाः, विशिष्टाः सेना नायकाः सन्ति, तेषां नामानि अहं संज्ञार्थं वदामि इति सः उक्तवान्। तथा अत्र के इति अत्र उपस्थापयति। भवान् नाम अत्र द्रोणः, भीष्मः, कर्णः, कृपः, अनन्तरम् अश्वत्थामा, विकर्णः, सौमदत्तिः। अत्र पाठभेदः अपि तत्र क्वचित् दृश्यते। सौमदत्तिस्तथैव च इत्यत्र सौमदत्तिर्जयद्रथः इत्यपि तत्र पाठः दृश्यते, परन्तु सामान्यतया सौमदत्तिस्तथैव च इत्येव दृष्टं मया। अस्तु, इदानीम् एते सर्वे अपि अस्माकं पक्षे विशिष्टाः नायकाः, सेनापतयः सन्ति इति वदति। अत्र विषयः कः इति चेत् वस्तुतः द्रोणस्य पुरतः द्रोणं प्रति सः दुर्योधनः वदति इति कारणेन अत्र प्रथमं द्रोणस्य विज्ञापनं सः करिष्यति। यथा भवान् इति प्रयोगेन प्रथमं द्रोणं वदति, ततः परम् अन्यान् सर्वान् अपि सः वदति इति विषयः। प्रथमं भवान्, भीष्मः, कर्णः एवम् अन्ये सर्वे अपि सन्ति इति प्रथमं द्रोणं वदति। अत्र समितिञ्जयः इत्येतत् पुनः कृदन्तपदं वर्तते। समितिं जयति इति समितिञ्जयः इति उपपदसमासः तत्र दृश्यते। पुनः समितिं नाम यः युद्धं जयति इति सः अर्थः। पुनः अश्वत्थामा इत्यत्र पुनः अश्वः इव थामा यस्य सः अश्वत्थामा इति उच्यते। इत्युक्ते अश्वः इव बलम् अथवा स्थितिः यस्य भवति सः अश्वत्थामा इति। पुनः विकर्णः इत्यत्रापि विशिष्टौ कर्णौ अथवा विशिष्टः कर्णः यस्य सः इति क्वचित् तत्र तस्य कर्णः विशिष्टः वर्तते इति दृश्यते। अयं तु दुर्योधनस्य अनुजः वर्तते। पुनः सौमदत्तिः अयं सोमदत्तस्य अपत्यं पुमान् इति सौमदत्तिः। पुनः दशरथः, दाशरथिः इतिवत् तत्रापि इकारान्तत्वं भवति। अन्यः विषयः, प्रथमं भवान् शब्दं प्रयुज्य अत्र द्रोणः ज्येष्ठः, श्रेष्ठः इति वक्तुं भवान् शब्दः प्रथमं प्रयुक्तः इति दृश्यते। तथा अत्र समितिञ्जयः इत्येतत् विशेषणं वर्तते। स शब्दः कृपस्य विशेषणं भवति। कृपः समितिञ्जयः इति दृश्यते। तथा व्याख्यानेषु पुनः दृष्टं मया अत्र समितिञ्जय पदं मध्यमनि न्यायेन उभयत्र सम्बध्यते इति। अत्र मध्यमनि न्यायेन उभयत्र इत्युक्ते अत्र कृपस्य अपि विशेषणं भवति, तथा अश्वत्थाम्नः अपि विशेषणं भवति समितिञ्जयः शब्दः। अतः अश्वत्थामस्य विशेषणं किमर्थं सः करोति, पुनः द्रोणस्य पुत्रः अश्वत्थामा इति कारणेन तस्य अपि किञ्चित् प्रौढत्वं दर्शयितुं तथा शब्दः मध्ये प्रयुक्तः इति व्याख्यानेषु दृश्यते। सो एवम् उक्त्वा भवान्, भीष्मः, कर्णः, कृपः, अश्वत्थामा, विकर्णः, सौमदत्तिः तथैव च अन्ये अपि सन्ति इति अग्रे वक्ष्यति। सो अयमेव श्लोकस्य भावः अत्र वर्तते। Thank you for watching this video online. If you have any queries or feedback about this session or series, post them in the comment section below. If you like to join the live course, you can use the link given in the description to register for the course and ensure that you meet the prerequisites of the course.
And if you like this video, please like and share this video with others. And धन्यवादः, वयं पुनः मिलिष्यामः.